नमो नमः। नमो नमः महोदय। विष्णुजी आरंभं करोतु। विष्णुजी कार्यक्रमस्य आरंभं करोतु। अस्तु, सादर नमस्काराः सर्वेभ्यो। नमो नमः महोदय। नमो नमः गुरुजी। नमो नमः। कृपया नमस्ते सर्वेभ्यः। कृपया सर्वे म्यूट भवन्तु। सर्वे म्यूट भवन्तु। इतोपि वीडियो अपि आन् कर्तुं शक्नुवन्ति। वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवन्दनयनां वन्दे मुकुन्दप्रियां वन्दे भक्तजनाश्रयं च वरदां वन्दे शिवं शङ्करं वन्दे शिवं शङ्करम्। आत्मा त्वं गिरिजामति साचरा प्राणा शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः संचारापदयो प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं श्रवणनयनजं वा मानसं वा अपराधं विहितम् अविहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शंभो। उत्तर प्रदेश संस्कृत संस्थानं निरन्तरं निखिले अपि उत्तर प्रदेशे संस्कृतस्य ध्वजं समुन्नेतुं विविधाः योजनाः सञ्चाल्यते। तासु अन्यतमा काचित् विशिष्टा Surveyor is the option of leave. हरि ओम, ध्वनि नागच्छति वा? आगच्छति महोदय। आगच्छति महोदय। आगच्छति महोदय। आगच्छामि महोदय। सर लीव का ऑप्शन कहाँ है? कृपया म्यूट करोतु दुर्गा महोदया। कृपया उत्तर प्रदेश संस्कृत संस्थानं निरन्तरं निखिलेपि उत्तर प्रदेशे संस्कृतस्य ध्वजं समुन्नेतुं विविधाः योजनाः सञ्चालयति। तासु अन्यतमा काचित् विशिष्टा ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः तस्याः एव अंतर्गतं मई मासस्य कक्षाणां माध्यमेन आयोज्यते समापन सत्रमिदम्। सत्रेऽस्मिन् भवतां सर्वेषां हार्दं स्वागतम् अभिनन्दनं च। अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य परमविदुषः अस्मन्मध्ये समागताः सन्ति। श्रीमत्यः सीना महोदयाः। एताः महोदयाः संस्कृत भारत्याः केरल प्रदेशस्य पत्रालय प्रमुखाः सन्ति। अत्र भवतीनाम् अभिनन्दनं स्वागतं च वर्तते। सरस्वती नमस्तुभ्यं वरदे कामरूपिणीं विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा सिद्धिर्भवतु मे सदा। मातुः सरस्वत्याः कृपा प्रसादं प्राप्तुं सरस्वती वन्दनायै सुमतिः सेठी महोदयां निवेदयामि। महोदया कृपया सरस्वती वन्दनां कृत्वा
सत्रस्य शुभारंभं कारयतु इति। नमो नमः महोदय। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। नाद ब्रह्ममयी जय वागीश्वरी नाद ब्रह्ममयी जय वागीश्वरी शरणं ते गच्छामः। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। त्वमसि शरण्या त्रिभुवनधन्या सुरमुनिवन्दितचरणा। त्वमसि शरण्या त्रिभुवनधन्या सुरमुनिवन्दितचरणा। नवरसमधुरा कविता मुखरा नवरसमधुरा कविता मुखरा स्मितरुचिरुचिराभरणा। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। आसीना भव मानसहंसे कुन्दतुहिन शशिधवले। आसीना भव मानसहंसे कुन्दतुहिन शशिधवले। हर जडतां कुरु बुद्धिविकासं हर जडतां कुरु बुद्धिविकासं सितपङ्कजरुचिविमले। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। ललितकलामयी ज्ञानविभामयी वीणा पुस्तकधारिणी। ललितकलामयी ज्ञानविभामयी वीणा पुस्तकधारिणी। मतिरास्तां नो तव पदकमले मतिरास्तां नो तव पदकमले। ऐकुण्ठाविषहारिणी जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। तव चरणौ प्रणमामः। नमो नमो महोदय। हरि ओम। एकं निवेदनमपि अस्ति। ये स्वस्वप्रस्तुतिं कुर्वन्ति ते वीडियो अपि अवश्यम् उद्घाटयन्तु। अस्तु, स्वकीयं वीडियो अपि अवश्यम् उद्घाटयन्तु कृपया। धन्यवादः महोदयायै भवती अति उत्तमरीत्या सुदर्शनै वन्दनां कृतवती। अधुना अस्मिन् एव क्रमे संस्थान गीतिकायै अहम् अंजलि महोदयां निवेदयामि। कृपया संस्थान गीतिकां प्रस्तौतु इति। अंजलि महोदया। संस्थान गीतिका। श्रुति सार भार विचार आरम ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयच्छ्रुतं संस्थान में
तर्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीय रचनासारकं गुणिमन्दिरम् भवभूतिपञ्चम वेद भारत भावन चन्दिरम् कवि कालिदास कलाकलापं दर्शयन् कवि संश्रितम् संस्थान में तर्जयतु भुवि उत्तरप्रदेश जमद्भुतम् प्राकृत कवित्व विकासकं मृदुपालिकाव्य विभावकं पुरुषार्थ पथ संसर्जकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनम लौकिकं बुध भावितम् संस्थान में तर्जयतु भुवि उत्तरप्रदेश जमद्भुतम् योग प्रयोग पुरोहिता दिसुराष्ट्र वैभव रक्षकम् निद्रानिमीलित चक्षुषां धृतमेव नेत्र विमोचकम् साहित्य दर्शन मूलभित्ति नवीन कवि गुण शोधकम् संस्थान में तर्जयतु भुवि उत्तरप्रदेश जमद्भुतम् संस्थान में तर्जयतु भुवि उत्तरप्रदेश जमद्भुतम्। धन्यवादः। धन्यवादः महोदयायै। अस्मिन् उत्तरप्रदेशजमद्भुतम् अस्मिन् एव क्रमे अहं स्वागतगीताया गीता वसिष्ठ महोदयाम् आह्वयामि। गीता वसिष्ठ महोदया कृपया महोदयायाः स्वागतं करोतु इति स्वागतगीतेन। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः गुरोगीर्वाणभाषायां त्वदीयं स्वागतं कुर्मः गुरोगीर्वाणभाषायां त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः दिनं नो धन्य एतद्यं दिनं नो धन्यतम् एतत् इयं मङ्गलमयी बेला दिनं नो धन्यतम् एतत् इयं मङ्गलमयी बेला वयं यत् भावुका एते त्वदीयं स्वागतं कुर्मः त्वदीयं वयं यत् भावुका एते त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः
न काचित् भावना भक्तिः न काचित् साधना शक्तिः न काचित् भावना भक्तिः न काचित् साधना शक्तिः परं श्रद्धा समश्लीभिः त्वदीयं स्वागतं कुर्मः परं श्रद्धा समश्लीभिः त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः किम् अधिकं भूमहे भक्तिमन् निवेदन्नेतदेवैकम् किम् अधिकं भूमहे श्रीमन् निवेदन्नेतदेवैकम् न बाला विस्मृति नेयः त्वदीयं स्वागतं कुर्मः न बाला विस्मृति नेयः त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। धन्यवादः महोदयाय। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः इति स्वागतगीतेन महोदयायाः स्वागतं कृतवती। यथा पुनरेकवारं धन्यवादः। सौवर्णं मणिमण्डितं तव तटं मुक्ताफलैर्गुम्फितं नीरं क्षीरसमं सुभोज्य विमलं राजीवगन्धोत्कटं नानादेशविहङ्गमार्गगमने कोलाहलं कुर्वताम् इत्थं हर्षमनित्यमेव सुखदं धन्यस्तडागाधिपः धन्यस्तडागाधिपः प्रणतिभावैः व्याहरामः स्वागतं शुभवन्दनं स्वागतं शुभवन्दनम्। अस्मिन् एव क्रमे समादानां स्वागतं कर्तुम् अस्माकं प्रशिक्षिका श्री मीना महोदयां सादरं प्रार्थयामि। मीना महोदया कृपया महोदयायाः स्ववचोभिः स्वागतं परिचयम् इतोपसंस्थानस्य वृत्तिकथनं करोतु इति। धन्यवादाः। सर्वेभ्यो नमस्कारः। वागार्थाविव सम्पृक्तौ वागार्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन अद्य समापन कार्यक्रमाः समाचरेत्। अस्मिन् कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतम् अभिनन्दनं च करोमि। अद्य अस्माकं सौभाग्यं यत् काचित् संस्कृत समुपासिका अस्मिन् कार्यक्रमे समागताः सन्ति। श्रीमती सीना मोहन महोदयाः। एता महोदयाः संस्कृत भारती केरल प्रदेशे पत्रालय प्रमुखा अस्ति। एताः महोदयाः केरल राज्ये कण्णूर जनपदे वसन्ति। महोदयाः 6 वर्षात् पूर्वं संस्कृतं न जानाति स्म, किन्तु कृतप्रयासेन महोदया
इदानीं धाराप्रवाहेण संस्कृत सम्भाषणं कुर्वती अस्ति। सा पत्राचार प्रमुखा अपि अस्ति। प्रतिवर्षं पत्राचार छात्राणां संयोजनं कृत्वा पुनः पत्राचार परीक्षां कुर्वती अस्ति। पुनः अन्यान् प्रेरणां दत्त्वा अन्यान् बहुजनान् सा समायोजितवती अस्ति संस्कृत भारत्यां। ततः बहवः जनाः अत्र अस्माकम् ऑनलाइन कक्षाणाम् अंतर्गते अपि आगत्य पठितवन्तः, ऑनलाइन शिक्षणमपि प्राप्तवन्तः। अतः महोदया निरन्तरं प्रतिदिनं बहु प्रयासं कुर्वती भवति। अतः तादृशी महोदयानाम् अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। अद्य महोदया अस्माकं सर्वेषां कृते स्वविचारान् पुनः सा कथं प्रयासं कृतवती यत् तस्याः मुखे धाराप्रवाह संस्कृत भाषा आगता, एतस्मिन् विषये अस्माकं पुरतः वदिष्यति। अतः अहं महोदयानां हार्दं स्वागतम् अभिनन्दनं च करोमि। अस्मिन् क्रमे सत्रस्य प्रेरणादायकानाम् अस्मत् संरक्षकानां मान्य निदेशकानां श्रीमतः विनय श्रीवास्तव महोदयानां च अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। संस्थानेन सञ्चालितायाः समस्त संभाषण योजनानां यः पर्यवेक्षणं करोति तस्मै योजना सर्वेक्षकेभ्यः श्री भगवान सिंह महोदयेभ्यः अपि अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। समग्र प्रशिक्षणं येषां नेतृत्वे सम्यक्तया सम्पद्यते तादृश प्रशिक्षण प्रमुखस्य श्रीमान् सुधीष्ट कुमार मिश्र महाभागानामपि अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। योजनायाः समन्वयने, कक्षा प्रबन्धने, प्रशिक्षक प्रबन्धने च निरन्तरं तत्पराणां प्रशिक्षण समन्वयकेषु श्री धीरज मैठाणी महोदयस्य हार्दं स्वागतम् अभिनन्दनं च करोमि। तत्सममेव अस्मत् साहाय्यं निरन्तरं कुर्वतो समन्वयकयोः श्री दिव्यरञ्जनः सुश्री राधा शर्मा इत्यनयोः अपि अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। तत्र सञ्चालकानां दीपमाला महोदयाः, अमित सामवेदी महोदयानां, विष्णु पाठकानां च अपि अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। कार्यक्रमे मंगलाचरणं, संस्थान गीतिका, स्वागत भाषणं, पुनश्च या कापि अत्र गतिविधि भवति एतासु गतिविधिषु ये प्रतिभागं करिष्यन्ति तेभ्यः सर्वेभ्यः शिक्षार्थिभ्यः अहं हार्दं स्वागतं करोमि। यथा महोदयेन उक्तं, विष्णु पाठक महोदय उक्तवान् यत् संस्थानस्य वृत्तम् अपि वक्तव्यमस्ति। अतः भवन्तः सर्वे अपि उत्तर प्रदेश संस्कृत संस्थानस्य विषये सर्वं जानन्ति एव। तथापि अहं किञ्चित् संक्षेपेण संस्थानस्य विषये वदामि। अस्य संस्थानस्य स्थापना दिसम्बर मासस्य 31तमे दिनाङ्के 670-900 वर्षे अर्थात 31 दिसम्बर 1976 तमे वर्षे अस्य संस्थानस्य स्थापना अभवत्। अस्य संस्थानस्य अनेके प्रकल्पाः चलन्ति, यथा संस्कृत भाषा शिक्षण योजना, यस्यां योजनायां भवन्तः सर्वे पठन्तः सन्ति। एषा योजना ऑनलाइन अपि चलति, ऑफलाइन अपि चलति। पुनः गृहे गृहे संस्कृत योजना अपि चलन्ति अस्ति। पुनश्च योग कक्षाः अपि चलन्ति, ज्योतिष कक्षाः, पुरोहित्य कक्षाः अपि प्रचलन्ति। तथा च संस्थानेन संस्कृत पुस्तकानाम् अपि प्रकाशं क्रियते प्रतिवर्षं। तत्र बालपत्रिकायाः प्रकाशनम् अपि क्रियते। संस्कृत क्षेत्रे ये विद्वांसाः संस्कृत कार्याणि कुर्वन्ति, संस्कृत क्षेत्रे ते योगदानं कुर्वन्ति, ये केपि संस्कृत क्षेत्रे कार्यं कुर्वन्ति विद्वांसाः, तेषां कृते अपि अस्माकम् उत्तर प्रदेश संस्थानं प्रतिवर्षं विविध पुरस्कारान् ददति। पुनः विविध पुरस्कारान् ददाति, पुनः राशिमपि ददाति पुरस्कार रूपेण।
पुनश्च अत्र यथा वयं UPSC अर्थात संघ लोक सेवा आयोगं वयं जानीमः एव। तत्र ये केपि जनाः संस्कृत विषयम् अवलम्ब्य सिद्धतां कुर्वन्ति तेषां कृते निःशुल्क कोचिंग अपि अस्माकम् उत्तर प्रदेश संस्कृत संस्थानं ददाति। ततः बहवः जनाः कोचिंग मध्ये आगत्य पठितवन्तः, उत्तीर्णः अपि अभवन्। लोक सेवा आयोग मध्ये तेषां सेलेक्शन अपि जातम् अस्ति। अतः सा योजना निःशुल्कमेव अस्ति। पुनः ये केपि UPSC सिद्धतां कर्तुम् इच्छन्ति संस्कृत विषयं स्वीकृत्य ते तत्र आगत्य सिद्धतां कर्तुं शक्नुवन्ति। पुनः ते तत्पदमपि अलङ्कर्तुं शक्नुवन्ति। तादृश उत्तर प्रदेश संस्कृत संस्थानं निरन्तरं निखिले अपि स्वयोजना माध्यमेन संस्कृतस्य प्रचार प्रसारं कुर्वन् अस्ति। अतः वयं तादृश उत्तर प्रदेश संस्कृत संस्थानस्य कृते वयं यत्किमपि वयं यथा अत्र किं करणीयमस्ति अस्माभिः, यत् कथं जनाः अत्र आगच्छेयुः, कथं जनानां ज्ञानं भवेत्, यत् एताः योजनाः अत्र चलन्ति तदनिमित्तं भवन्तः सर्वे एव सन्ति। अहं तु एका एव, किन्तु भवन्तः बहवः। इदानीं चिन्तयतु, यदि अहं एकस्य कृते वदामि चेत् कति जनाः भवन्? 2 जना। तथैव भवन्तः अपि सर्वे यदि प्रत्येक व्यक्ति एकमेकं जनं सूचयति चेत् उत्तर प्रदेश संस्कृत संस्थाने किं भवति, पुनः किं कथं वयं तत्र प्रवेशं कर्तुं शक्नुमः, कथं वयम् अग्रे गन्तुं शक्नुमः संस्कृत क्षेत्रे। तदनिमित्तं यदि वयं माध्यमं भविष्यामः चेत् संस्कृत मातुः सर्वत्र जय जयकारः भविष्यति। अतः सर्वे कृपया निरन्तरं प्रयत्नशीलाः भवन्तु, अन्यान् प्रेरयन्तु, पुनः भवन्तः अपि प्रेरिताः भवन्तु। अतः एतदुक्त्वा अहं विरमामि। जयतु संस्कृतं, वदतु भारतं। धन्यवादाः। धन्यवादाः महोदयायै। भवती बहु माध्यमेन बृहत् वाक्यम् उक्तवती, अतः पुनरेकवारं धन्यवादः। अस्मिन् एव क्रमे सुभाषिताय अहं महोदयाम् आह्वयामि, कृपया सुभाषितं करोतु इति। माधवी महोदय। नमो नमः। पुस्तकस्थातु या विद्या परहस्तगतं धनं, कार्यकाले समुत्पन्ने न सा विद्या न तद्धनं। भावार्थ: शिक्षा सा एव सम्यक् यस्याः प्राप्ते अनन्तरं वयं स्वस्य आचरणे समावेशं कर्तुं शक्नुमः, तथा स्वस्य समीपे सः धनं सम्यक् अस्ति यस्य आवश्यकतायां वयं सम्यक् उपयोगः कर्तुं शक्यते। पुस्तके लिखितं ज्ञानम् एवं अन्यस्य हस्ते यः धनं गच्छति तस्य आवश्यकतायां किमपि प्रयोजनं न भवितुं शक्नोति। नमो नमः। धन्यवादः। अति उत्तमम्, अति सुन्दरम्। अस्मिन् एव क्रमे इतोपि सुभाषिताय अहं मोहन महोदयां प्रार्थयामि। कृपया मोहन महोदया सुभाषितं श्रावयतु। नमो नमः महोदय। आमां। अन्नदानं परं दानं। विद्यायाम् अन्नदानं परं दानं, ततः परं विद्या। अन्नेन क्षणेक तृप्ति, विद्यायां तु यावज्जीवया। अन्नदान परम दान है, लेकिन उससे भी बढ़कर विद्यादान है। अन्नदान से आपकी एक क्षण की तृप्ति हो जाती है, लेकिन विद्या आपके साथ जीवन भर रहती है। नमो नमः महोदय। आलस्यां कुतः विद्या, अविद्या कुतः धनम,
अधनम कुतम मित्रम, अमित्रम कुतः सुखम। आलस्य, जो आलस्य करता है उसे विद्या नहीं प्राप्त होती, जिसे विद्या नहीं आती उसे धनम प्राप्ति नहीं होती, और जिसे धनम प्राप्ति नहीं होती उसे मित्र का लाभ नहीं होता। जिसे मित्र नहीं होते उसको कोई सुख नहीं मिलता। नमो नमः महोदय। धन्यवादः महोदयाय। अयं निजः चरो वेत्ति। सर्वेषां कृते निवेदनम् अस्ति, सर्वे कृपया वीडियो ऑन कुर्वन्तः भवन्तु। वयं चित्राणि अपि स्वीकुर्मः, पुनः समाचारे अपि दद्मः, अतः सर्वे वीडियो ऑन कृत्वा उपविशन्तु। अयं निजः चरो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् अस्मिन् एव क्रमे सुभाषितान्ताक्षर्यै अहं पल्लवी महोदयां, अंजलि महोदयां, राजश्री महोदयां च कारयामि। अंजलि, शैला महोदया, राजश्री महोदया, पल्लवी महोदया, सुभाषितान्ताक्षर्यै। सर्वेभ्यो नमस्कारः। पल्लवी भगिनी नमस्कारः, राजश्री भगिनी, शैला भगिनी। आं भगिनी। सर्वे कुत्र सन्ति? आगच्छन्तु। सम्यक् भगिनी, अत्रैव स्मः। अद्य वयं सुभाषिताम् अन्ताक्षरीं कुर्मः, अतः राजश्री भगिनी आरम्भं करोतु। धन्यवादः। विद्या विवादाय धनं मदाय शक्तिः परेषां परपीडनाय खलस्य साधु विपरीतमेतत् ज्ञानाय दानाय च रक्षणाय। तपोनदानं ज्ञानं न शीलं न गुरो न धर्मः लोके विभारभूता मनुष्याश्चरन्ति। तकार तक्षकस्य विषं दन्ते मक्षिकायाश्च मस्तके वृश्चिकस्य विषं पुच्छे सर्वाङ्गे दुर्जनस्य च किमस्ति च चन्दनं शीतलं लोके चन्दनादपि चन्द्रमा चन्द्रचन्दन्योर्मध्ये शीतला साधु संगति। अंजलि भगिनी वदतु। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव। राजश्री भगिनी वदतु। विदेशेषु धनं विद्या व्यसनेषु धनं मतिः परलोके धनं धर्मः शीलं सर्वत्र वै धनम्। माता शत्रु पिता वैरी येन बालो न पठितः न शोभते सभा मध्ये हंस मध्ये बको यथा। शैला भगिनी बहु सम्यक् अस्ति भगिनी। अंजलि भगिनी, राजश्री भगिनी, पल्लवी भगिनी धन्यवादः बहु सम्यक् उक्तवत्यः। धन्यवादः।
धन्यवादः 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 अञ्जल्यै शैल्यै पल्लव्यै च धन्यवादः। अस्मिन् एव क्रमे अहं पुष्पा महोदयाम् आह्वयामि। पुष्पा महोदया कृपया सुभाषितकथनं करोतु इति। वदामि। अहं पुष्पाधारा अस्मि। सर्वेभ्यो नमो नमः। सुभाषितम् अरक्षितं तिष्ठति दैवरक्षितं सुरक्षितं देवहतं विनश्यति जीवते नाथोऽपि वने विसर्जितः कृतप्रयत्नोऽपि गृहे विनश्यति यस्य रक्षणस्य कृते कोऽपि नास्ति तस्य रक्षणम् ईश्वरः करोति। एतस्य विपरीतः यदि ईश्वरः विरुद्धः भवति तर्हि यदि जनान् अपि रक्षन्ति तर्हि वस्तु अथवा प्राणी गमनसमये नष्टः भविष्यति। वने अवशिष्टाः अनाथाः अपि स्वस्य दैवस्य कारणेन जीविताः भवति, परन्तु दैवेन हतः व्यक्तिः गृहे बहु प्रयत्नेन अपि नष्टः भवति इति। ओम धन्यवादः। धन्यवादः महोदयायै। शिवं महोदयां निवेदयामि, कृपया शिवं महोदयः सुभाषित कथनं करोतु इति। नमो नमः महोदय। सर्वेभ्यो नमो नमः। सुभाषितं जलबिंदु निपातेन क्रमशः पूर्यते घटः सा हेतु सर्वविद्यानां धर्मस्य च धनस्य च अर्थः यथा घटः जलेन बिंदु पूर्णं भवति तथैव सर्वं ज्ञानं धर्मं धनं च वयम् अभ्यासेन प्राप्नुमः। अयं श्लोकः अस्मान् उपदिशति यत् धैर्येण नित्यप्रयत्नेन च बृहत् लक्ष्याणि प्राप्तुं शक्यन्ते। हरि ओम। विष्णुजी वदतु। हंसा त्वं सुरसुन्दरी गतिगुरुर्गङ्गा तरङ्गावलीं निर्धौताङ्घ्रिपारमानसरो वासी विहङ्गाधिपः न च क्षीरं न च मौक्तिकं न च सुधा नाम्भस्सुजातं क्वचित् चैकेनाञ्जलिना कथं कथमहो कुर्यां सपर्या तव कुर्यां सपर्यां तव। अधुना सः समयः आगतः यस्य प्रतीक्षा औत्सुक्येन वयं कुर्वन्तः स्मः। अहं नाधिकं विलम्ब्य संस्कृतस्य परमविदुषी अस्मन्मध्ये समागताः संस्कृतभारती प्रमुखाः देवभूमिवास्तव्यान् देववाणी समुपासिकाः सीना महोदयाः सादरं विनिवेदयामि यत् स्वीयाः आशीर्वचनेन अस्मान् अभिषिञ्चन्तु। श्रीमत्यः सीना महोदयाः। नमस्कारः। सर्वेभ्यो नमस्कारः। अत्र उत्तरप्रदेश संस्कृत संस्थान लखनऊ द्वारा संचालितं सद्य संस्कृत भाषा शिक्षण कक्षान्तर्गतं समापन सत्रे
प्रेरकारूपेण अहम् अत्र आगतम्। अत्र उपस्थिताः संस्कृतबान्धवानां, संस्कृतप्रेमिणां, पण्डितानां, छात्राणां कृते मम नमस्कारः। वयं सर्वे भारतीयाः। भारतदेशे अनेकाः भाषाः सन्ति। भारतदेशस्य प्राचीनभाषा अस्ति संस्कृतम्। सर्वासु भारतीयभाषासु संस्कृतपदानि सन्ति। संस्कृतभाषा अन्यासां भारतीयभाषाणां जननी अस्ति। ऋग्वेदः विश्वस्य प्राचीनतमः ग्रन्थः इति अद्वितीये सर्वे अङ्गीकुर्वन्ति। ऋग्वेदस्य भाषा संस्कृतमेव, अतः विश्वस्य प्राचीनतमा भाषा संस्कृतम् इत्यत्र संशयः नास्ति एव। संस्कृतं केवलं प्राचीनतमा भाषा इत्येव न, सा देवभाषा अस्ति, पुण्यभाषा अस्ति। भारतदेशस्य सम्पूर्णं विज्ञानं संस्कृतग्रन्थेषु अस्ति। रामायणं, महाभारतं, दर्शनशास्त्रं, वेदाङ्गं, वेदाः, वैद्यशास्त्रम् इत्यादयः सर्वे ग्रन्थाः भाषया एव सन्ति। अतः एतस्य ज्ञानस्य कुञ्जिका अस्ति संस्कृतभाषा। तां कुञ्जिकां विना अस्माकं जनभण्डारः रूपी कदापि कुञ्जिका तां कपाटिकायाः उद्घाटनम् असम्भव्यम्। अतः संस्कृतभाषायाः अध्ययनम् अत्यन्तम् आवश्यकम् अस्ति। अहं संस्कृतं 6 वर्षात् पूर्वमेव पठनम् आरम्भं तत्पूर्वम् अहं संस्कृतभाषा किमपि न जानामि। संस्कृतपठनम् आरम्भं करोति, तदनन्तरं संस्कृतभाषाहं किञ्चित् अधिकम् इच्छां भवति। तदनन्तरं प्रतिदिनं 5 वादने उत्थाय मम सख्यः सह मिलित्वा संस्कृतपठनम् आरम्भं कुर्मः। तदैव सर्वे इतोपि अधिक संस्कृतं वक्तुम् अहम् इच्छामि। संस्कृतं भारतस्य प्राचीनशास्त्रीय भाषा, यस्मिन् विश्वस्य प्रथमग्रन्थः, तदैव अहम् उक्तवती ऋग्वेदः इति। वर्तमानसंस्कृतं किञ्चित् पर्यन्तं भिन्नम् आसीत्। वैदिकसंस्कृतमिति संज्ञा भवति। प्रत्येकं वेदस्य प्रतिसख्या इति प्रसिद्धं व्याकरणपुस्तकम् आसीत्। प्रतिशाख्यैः नास्ति, प्रतिशाख्यैः शब्दादिव्याकरण बिन्दुरूपाणि व्याख्यातानि। पश्चात् एतावन्तः व्याकरणस्य विद्यालयाः विकसिताः। अस्मिन् काले एकं विशालं साहित्यं, वेदाः, ब्राह्मणग्रन्थाः, आरण्यकाः, उपनिषदाः, वेदाङ्गः च अस्तित्वं प्राप्तवन्तः। यत् वैदिकसंस्कृते लिखितं वैदिकसाहित्यम् इति वक्तुं शक्यते स्म। पाणिनि ईशात् पूर्वं 500 वर्षे आसीत्। पाणिनिमहर्षि संस्कृतभाषायाः विकासे महान् स्थलः आसीत्। सः स्वसमये प्रचलितानां प्रायः
दशव्याकरणविद्यालयानां संक्षिप्तीकरणं कृत्वा अष्टाध्यायी इति व्याकरणस्य गुरुपुस्तकं लिखितवान्। यत् परवर्तिकालस्य दीपरूपेण कार्यं कृतवान्। साहित्यिक संस्कृतं वाच्यसंस्कृतं साहित्यसंस्कृतं वाच्यसंस्कृतं च पाणिनीयस्य व्यासाव्यवस्थाम् अनुसृत्य आसीत्। तदेव सत्यम्। अद्य पाणिनीयस्य अष्टाध्यायी इत्यस्य स्पर्शशिलायां संस्कृतभाषायाः सम्यक् व्यवस्थापरीक्षणं भवति। एतत् वर्षात् पूर्वं पाणिनिमहर्षिः कथम् एतत् रूपेण अष्टाध्यायी लिखितम् इति वक्तुं चिन्तनमपि कर्तुं न शक्नुमः। इतोपि अहं चिन्तयामि पाणिनिः एकः मनुष्यः नास्ति, पाणिनिमहर्षि एतत् दैवमिति अपि अहं चिन्तयामि। एकवारं पठितुसमये अष्टाध्यायी पठितुसमये अहं चिन्तयामि भगवान् पाणिनिः इति वक्तुमेव अहम् इच्छामि। संस्कृतं इतोपि अर्थः अथवा अहं चिन्तयामि ग्रीक् भाषायाः लैटिकभाषायाः च पूर्वमेव परिचितः विलीयमर्जन्यः संस्कृतस्य सम्पर्कं प्राप्य संस्कृतं ग्रीक् भाषायाः अपेक्षया अधिकं सिद्धं। लाटिन् भाषायाः अपेक्षया अधिकं प्रचुरम् उभयतः अपि परिष्कर्तुं न इति परिष्कृतं च इति टिप्पणीं कृतवान् सः अवदत्। भारतीय परम्परानुसारं संस्कृतभाषायाः आरम्भः अन्तश्चः नास्ति, शाश्वत इति स्वयमेव जातः ईश्वरः तत् निर्मितवान्। दिव्यमस्ति, शाश्वत अस्ति, प्रथमं वेदेषु प्रयुक्तं, तदनन्तरम् अन्यक्षेत्रेषु व्यञ्जनसाधनं भारते परवर्तिन भाषा साहित्यस्य च स्रोतः संस्कृतमस्ति। संस्कृततः पाली प्राकृतं च प्रथमं विकसितं। पाली बौद्धविचारस्य व्याख्यानसाधनत्वेन गृहीता। जैनसिद्धान्तप्रसाराय प्राकृतस्य प्रयोगः च कृतः। अधिकांशं बौद्धसाहित्यं पालीभाषायां जैनपन्थस्य च प्राकृतभाषायां लिखितमस्ति। बौद्ध-जैनसाहित्यस्य अपि विशालः प्रमाणः युगपत् संस्कृते लिखितः। भारतस्य विभिन्नेषु भागेषु प्राकृतभाषायाः भिन्नाः छायाः आसन्। अतः तेषां नाम पैशाजी, शौरसेनी,
मगधी अर्थः मगधी महाराष्ट्री इति च अभवत्। एतानि प्राकृतानि सप्तशती कर्पूरमञ्जरी इत्यादीनाम् अलङ्कृत काव्यलेखनार्थं तथा च संस्कृत नाट्येषु महिलानाम् अनपटपत्राणां च संवादरूपेण प्रयुक्ताः आसन्। प्रत्येकं प्रकारात् प्राकृततः पैशाची अपभ्रंशः शौर्सेनी अपभ्रंशः इत्यादयः समान नामधारिणः विविधाः अपभ्रंशभाषाः विकसिताः। एतेभ्यः अपभ्रंशभाषाभ्यः आधुनिकभारतीयभाषाणां विकासः भवति। भारतस्य राजभाषा हिन्दी शौरसेनी अपभ्रंशात् विकसिता अस्ति। कथ्यते यत् भारतस्य उत्तरभागे प्रयुक्ताः सर्वाः आधुनिकभारतीयभाषाः संस्कृततः विकसिताः सन्ति। तथा च दक्षिणभारतस्य अन्याः आधुनिकभारतीयभाषा तमिळ्, मलयाळं, कन्नडः, तेलुगुः च द्राविडभाषा परिवर्तनात् विकसिताः सन्ति। दक्षिणभारतीय MIS संस्था संस्कृतभाषायाः सुसमृद्धा पोषिताः च सन्ति। साहित्यविषये इतिहासः संस्कृतसाहित्यं मानवजीवनम् इव विशालमस्ति। मनुष्यजीवनस्य चत्वारः उद्देश्याः सन्ति, ये पुरुषार्थः इति उच्यन्ते। धर्मार्थकाममोक्षस्तथा धर्मः मनुष्यस्य कर्तव्यदायित्वयोः कृते तिष्ठति। अर्थः मौद्रिकावश्य कथानां सम्प्रेषणं करोति। कर्म सर्वप्रकारस्य मानविकयातमानां कृते तिष्ठति। तथा च मोक्षः जन्म पुनर्जन्म मुक्तिः लौकिकसंलग्नता च। मानवजीवनस्य एतान् चत्वारि लक्ष्याणि यत्किमपि साहित्यं परितः भवति। संस्कृतसाहित्ये सर्वप्रथमं वेदाः प्रस्तुताः ये धर्माधाराः सन्ति। वेदाः धर्मस्य मूल्यं। चत्वारः वेदाः ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः। ब्राह्मणग्रन्थाः वैदिकसाहित्यं व्याख्याय यत्नं कर्तुं विस्तृतं प्रक्रियां ददाति। आरण्यकाः उपनिषदश्च वेदानाम् आन्तरिकार्थस्य वैराग्यमार्गस्य च चर्चां कुर्वन्ति। मोक्षपुरुषार्थः प्रतिशाख्या वेदानां व्याकरणविषयान् व्याख्यायन्ते। षड् वेदाङ्गाः अर्थात् शिक्षा, व्याकरणं, कल्पः, छन्दः, निरुक्तः, ज्योतिषः च वेदानां सहायकाः भवन्ति। भारतीय
परम्परानुसारं वेदः कस्यचित् लेखकेन न लिखितः, किन्तु वस्तुतः ईश्वरस्य श्वसनः एव। वेदः द्रष्टृभिः ऋषिभिः दृष्टः, पश्चात् व्यासेन द्रष्टा चतुर्णां संहितासु विविधा कृता। केचन विद्वांसः मन्यन्ते यत् वेदाः भिन्न भिन्न दृष्टाभिः रचिताः, षट्सहस्रम् ईषुतः 500 ईषत् पूर्वं यावत् अनुमानितम्। शेषु वैदिक साहित्यं 600 ईषत् पूर्वं सम्पन्नं स्यात्। वाल्मीकिः प्रथमः लौकिककालस्य लेखनं कृतवान्। लोके काव्यः, सः रामायणं महाकाव्यं लिखितवान्, यस्य परवर्ती साहित्ये महत् प्रभावः अभवत्। अद्यत्वेपि वाल्मीकिः नवीनतमं काव्यं लिखितम् अस्ति, रामायणस्य लेखनं 500 ईषत् पूर्वं 500 वर्षं। पश्चात् कालिदासः, अश्वघोषः इत्यादयः कवयः गुप्तकालपर्यन्तं योगदानं दत्तवन्तः। भारवी, भट्टी, कुमारदासः तथा माघः सर्वे महाकाव्यं लिखितवन्तः। यद्यपि संस्कृतसाहित्यस्य बहुभागः दिवसस्य प्रकाशं दृष्टवान्, परन्तु अद्यपि बहु अधिकं संस्कृतसाहित्यं पाण्डुलिपिरूपेण स्थितं प्रकाशनस्य प्रतीक्षां कुर्वन् अस्ति। एतानि MS सामान्यसंस्कृत पुस्तकालयेषु संस्कृत विद्यानानां गृहेषु च स्थापितानि सन्ति, येषाम् उत्तराधिकारिणः एतत् महत् कार्यमस्ति। संस्कृतभाषायाः उद्धारणेन एव भारतदेशस्य अभिवृद्धिः भविष्यति। अतः संस्कृतजनन्याः उद्धारणं प्रेरणं च तस्याः पुत्राणाम् अथवा अस्माकं कर्तव्यमस्ति। तदर्थं लक्नौ मार्गदर्शकः निदेशकः महोदयः कठिनप्रयत्नं करोति। महोदयस्य प्रयत्नेन अनेकाः छात्राः प्रतिमासं संस्कृतस्य अध्ययनं कुर्वन्ति। अनेकाः कक्ष्याः प्रतिमासं प्रचलन्ति। तथैव मीना भगिनी निरन्तरप्रयत्नं कुर्वन्ती अस्ति। अस्यां कक्ष्यायां भागं स्वीकर्तुं साहाय्यं कर्तुं च मया अवसरः प्राप्तः। इत्यस्मिन् विषये महान्तं सन्तोषम् अनुभवामि। भवत्या संस्कृतभाषा पोषणार्थं क्रियमाणेषु कार्येषु मम प्रार्थना शुभाशयाः च। अद्य मुख्यातिथिः स्थानं दत्त्वा दीयमानाय आदराय अहं धन्यवादं समर्पयामि। सर्वेभ्यो धन्यवादः।
शुभाशयाः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः महोदयायै। भवदीय मार्गदर्शनं वयं पाथेयरूपेण स्वीकृत्य कार्यं करिष्यामः। पुनः धन्यवादाः। धन्या भारतभूरेशा, धन्यास्माकं परम्परा, धन्यास्माकं परम्परा। समागतेभ्यः धन्यताम् आविष्कर्तुं कुशलतया ऑनलाइन संभाषण योजनायाः अस्याः प्रशिक्षकां दीपमाला महोदयां शासनेऽहं प्रार्थयामि। कृपया धन्यवाद ज्ञापनं करोतु इति। अस्तु, धन्यवादः भ्राता। हरि ओम्। आं हरि ओम् आगच्छति। गंगा हरि ओम्। आं ध्वनिः आयाति महोदय। विष्णु जी भवान म्यूट करो तू। इदानीं वदतु भगिनी, वदतु। गंगा हरि ओम्। बोलिए, आप म्यूट है दीपमाला जी, बोलिए, वदतु इदानीं। नारायण प्रियमनङ्गमदापहारम् वाराणसीपुरपतिं भज विश्वनाथं। वाराणसीपुरपतिं भज विश्वनाथम्। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन समापन सत्रं समाचरते। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनम्। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विदुष्यः अस्मिन् मध्ये समागताः सन्ति। एताः महोदयाः केरल राज्ये संस्कृत विश्वविद्यालये व्याकरण शास्त्रे कार्यकृति एवं संस्कृत भारती पत्रालय प्रमुखारूपेण समलङ्कृता। अद्यस्मिन् समापन सत्रे संस्कृतस्य सम्पासिकाभ्याः श्रीमत्याः सीना मोहनः महोदय पुनः एकवारं हार्दं धन्यवादं व्याहरामि। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः श्री विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः या पर्यवेक्षकं करोति तस्मै योजना सर्वेक्षकेभ्यः श्री भगवान सिंह महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीश मिश्र महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने, कक्षा प्रबन्धने, प्रशिक्षक प्रबन्धने च निरन्तरं निरतेभ्यः प्रशिक्षक समन्वयकेभ्यः श्री धीरज मैथाड़ी महोदय, श्री दिव्यरंजन महोदय, सुश्री राधा शर्मा महोदया इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सहकृतवदेभ्यः
मीना महोदया, अमित सामवेदी महोदय, विष्णु पाठक महोदयश्च इति एतेभ्यः हार्दं हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणं, संस्थान गीतिका, प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पुनः पुनरेकवारं सर्वेभ्यः सादरं धन्यवादाः। नमो नमः। धन्यवादाः। या सर्वेषां कृते धन्यवादं कृतवती तस्यै महोदयायै अहं सादरं धन्यवादं वितनोमि। सत्रम् इदं भवतां समागतानां समुपस्थितायाः प्रतिभागिनां सहभागितया ज्येष्ठानां मार्गदर्शनेन प्रशिक्षक बान्धवानां सहयोगेन च सम्पन्नम्। तावत् शान्तिमन्त्राय सूचनादानाय च अहम् अमित सामवेदी महोदयाम् आह्वयामि। कृपया शांति मंत्र सूचना दानं करोतु इति। हरि ओम, नमस्कारः सर्वेभ्यः। नगरे नगरे ग्रामे ग्रामे। अच्छा, प्रथम सूचनां ददामि वा अनन्तरम्? अनन्तरम्। अनन्तरम्। प्रथमं तु शान्ति। अस्तु। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा, ज्ञान जला गति सारा, छल छल कल कल प्रवहतु दिश दिश पावन संस्कृत धारा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। अस्तु, सर्वेभ्यो नमस्कारः। तो सम्प्रति सूचनाः। तो एका तो सर्वप्रथम सूचना एषा अस्ति यत् अद्य भवतां सर्वेषां मई मासस्य कक्षायाः समापनसत्रमासीत्। पुनः श्वः मई मासस्य परीक्षा भविष्यति। श्वः इत्युक्ते 1-31 दिनाङ्के। अस्तु, तो 1-31 दिनाङ्के भवतां सर्वेषां परीक्षा भविष्यति। अच्छा, प्रथम स्तरीय परीक्षा इत्युक्ते फर्स्ट लेवल या परीक्षा भविष्यति। सा परीक्षा तु 7:00 8:00 पर्यन्तं परीक्षा अस्ति। पुनः द्वितीय स्तरीयम् अर्थात् सेकेंड लेवल या परीक्षा अस्ति तदस्माकं 8:00 9:30 पर्यन्तं परीक्षा भविष्यति। तो अहं चिन्तयामि यत् भवन्तः सर्वेपि अधिकाधिकं परीक्षायां भागं गृह्णन्ति। अस्तु, सर्वेपि अधिकाधिक अत्र प्रतिभागं करोतु, परीक्षां ददतु, लिखन्तु च। पुनः द्वितीया सूचना एषा यत् अहं 2-3 भवतां गूगल मीट मैसेज बॉक्स उपरि तत्र पञ्जीकरणाय एकं सन्देशमपि प्रेषितवान् अस्मि। तो तत् भवन्तः वदन्ति न यत् महोदय गुरुदक्षिणा किम्? तो वयं तो धनं न स्वीकुर्मः, किन्तु धनस्थाने इत्युक्ते फीस् स्थाने एकम् एव अहं वदामि यत् तद् यद् पञ्जीकरणं लिङ्क् अस्ति अथवा तत् सन्देशम् अस्ति तद् भवन्तः स्वीकृत्य सर्वत्र प्रसारयन्तु। इत्युक्ते यदि एकः जनः 10 जनान् आनयति चेत् तस्य तदेव फीस् अस्ति, इत्युक्ते गुरुदक्षिणा अस्ति। सम्यक् अस्ति? तो एषा एव सूचना अस्ति। पुनः अस्माकम् अग्रिमं कक्षा यद् जून मासस्य अस्ति तद् 5 दिनाङ्कतः आरम्भः भविष्यति। अस्तु, धन्यवादाः। नमो नमः। धन्यवादाः। धन्यवादः महोदय। धन्यवादः सर्वेभ्यः।
भविष्यन्ति वा अमित महोदय? जी वयमेव खलु वयमत्रैव दीपमाला जी विष्णु जी। हाँ इदानीं एकवारं यत् कर्तृत्व आगच्छामः तदा सम्यक् भविष्यति न। सर्वेपि भवता शयनं न करिष्यते। सर्वेपि गन्तुम् अर्हन्ति सम्प्रति। परीक्षा कल है महोदय? आमां श्वः अस्ति परीक्षा।